गणेशाय नमः। अथ श्री सूत प्रोक्ता शिवनाम महिमा स्तोत्रम्। महेश नामामृतदिव्यधारा परिप्लुप्तांगो दवमध्यगोपी न शोकमाप्नोति नरो यतोऽहं संरक्षितो वह्निगतः शिवेन। यतो विभूतिकवचः शिवनामास्त्रपाणयः चत्वार एव यामी यश्चक्रुर्युद्धं पुरा मुदा ब्रह्महत्या सहस्राणि पुरा कृत्वापि पुलकसः शिवेति नाम विमलं श्रुत्वा मोक्षं गतः पुरा। एतेऽपि प्रथमः शुद्धः शिवनामामृतासनः इन्द्राद्यर्चितपादाब्जः वसन्ते शिवसन्निधौ शिवनामैव संसार महारोगैकशामकं नान्यत् संसाररोगस्य शामकं दृश्यते मया। शिवशङ्कररुद्रेति महादेवेति यन्मया पूर्वमुच्चरितं युद्धे जयस्तेनाभवन्मम। शङ्करेश महेशेति नाम दिव्यं महावने पुरा सुतं पिशाचेन ततस्तस्मात् समोचितः समस्तवेदवेदान्त सारभूतं शिवप्रदं शिवनामामृतं दिव्यं पेयं सर्वार्थसाधकं ये सन्ततं शङ्करमादरेण मनः सरोजासनसन्निविष्टं ध्यायन्ति शम्भो स्मरणानुरक्तः त एव धन्याः शिवसम्मताश्च। शिवनाममृताप्लुष्ट रसनः शिवपूजकः शिवध्यानरता नित्यं सन्ति धन्यः क्वचित् क्वचित्। यतो विभूतिकवचः शिवनामास्त्रपाणयः चत्वार एव यामी यश्चक्रुर्युद्धं पुरा मुदा ब्रह्महत्या सहस्राणि पुरा कृत्वापि पुलकसः शिवेति नाम विमलं श्रुत्वा मोक्षं गतः पुरा। एतेऽपि प्रथमः शुद्धः शिवनामामृतासनः इन्द्राद्यर्चितपादाब्जः वसन्ते शिवसन्निधौ शिवनामैव संसार महारोगैकशामकं नान्यत् संसाररोगस्य शामकं दृश्यते मया। शिवशङ्कररुद्रेति महादेवेति यन्मया पूर्वमुच्चरितं युद्धे जयस्तेनाभवन्मम। शङ्करेश महेशेति नाम दिव्यं महावने पुरा सुतं पिशाचेन ततस्तस्मात् समोचितः समस्तवेदवेदान्त सारभूतं शिवप्रदं शिवनामामृतं दिव्यं पेयं सर्वार्थसाधकं ये सन्ततं शङ्करमादरेण मनः सरोजासनसन्निविष्टं ध्यायन्ति शम्भो स्मरणानुरक्तः त एव धन्याः शिवसम्मताश्च। शिवनाममृताप्लुष्ट रसनः शिवपूजकः शिवध्यानरता नित्यं सन्ति धन्यः क्वचित् क्वचित्। यतो विभूतिकवचः शिवनामास्त्रपाणयः चत्वार एव यामी यश्चक्रुर्युद्धं पुरा मुदा ब्रह्महत्या सहस्राणि पुरा कृत्वापि पुलकसः शिवेति नाम विमलं श्रुत्वा मोक्षं गतः पुरा। एतेऽपि प्रथमः शुद्धः
शिवनामामृतासनः इन्द्राद्यर्चितपादाब्जः वसन्ते शिवसन्निधौ शिवनामैव संसार महारोगैकशामकम् नान्यत् संसाररोगस्य शामकं दृश्यते मया शिवशङ्कररुद्रेति महादेवेति यन्मया पूर्वमुच्चरितं युद्धे जयस्तेनाभवन्मम शङ्करेश महेशेति नाम दिव्यं महावने पुरा सुतं पिशाचेन ततस्तस्मात् समोचितः समस्तवेदवेदान्त सारभूतं शिवप्रदं शिवनामामृतं दिव्यं पेयं सर्वार्थसाधकं ये सन्ततं शङ्करमादरेण मनः सरोजासनसन्निविष्टं ध्यायन्ति शम्भो स्मरणानुरक्तः त एव धन्याः शिवसम्मताश्च शिवनामामृताप्लुष्ट रसनः शिवपूजकः शिवध्यानरता नित्यं सन्ति धन्यः क्वचित् क्वचित्।